नमो नमः। भारतीय संस्कृत्यालोचना प्रसंगे यदा ऋषीणां मुनीनां कवीनां ज्ञानिनां वचनं समायाति वचनानि समायान्ति तदा अस्माकं कृते वचनं हितकरं भवति, वचनानि हितकराणि भवन्ति। एकं सुवचनम् एव संगृहीतमस्ति, यथा न हि शूरा विकथन्ते दर्शयन्तेव पौरुषं। शूराः सन्ति, ते वृथा गर्वं न कुर्वन्ति, किन्तु वीरतां प्रदर्शयन्ति। अस्माकं वीराः एव सीमान्तक्षेत्रे काश्मीरक्षेत्रे अरुणाचलतः एव आरभ्य श्रीनगरं यावत् पुनश्च एव तत्रैव वर्तते राजस्थान इत्यत्र अग्रे गत्वा तस्मिन् क्षेत्रे ये वीराः अस्माकं देशस्य रक्षां कुर्वन्ति ते विना कारणम् आक्रमणं न कुर्वन्ति, ते एव भारतं संरक्षन्ते। अतः तेषां पौरुषप्रदर्शनं समीचीनम् अस्ति। अस्माकं देशरक्षार्थं वृथा गर्वं कुर्वन्ति इति कथनं न तु एव समीचीनं वर्तते, न तु प्रासङ्गिकं वर्तते। समयानुसारेण तेषां वीरता एव प्रदर्शिता भवति। इदं वचनम् अस्माकं देशं एकता रज्ज्वा बद्धुं बहु आवश्यकम् अस्ति इति चिन्तयित्वा प्रदत्तमस्ति अत्र। अस्तु, नमो नमः।